वेदसे भजे नित्यं महावीरो धनं देहि च नमस्कृतम्। ॐ हनुमते पवननन्दनाय रामचन्द्राय वेदसे भजे नित्यं महावीरो धनं देहि च नमस्कृतम्। ॐ हनुमते पवननन्दनाय रामचन्द्राय वेदसे भजे नित्यं महावीरो धनं देहि च नमस्कृतम्। ॐ हनुमते पवननन्दनाय रामचन्द्राय वेदसे भजे नित्यं महावीरो धनं देहि च नमस्कृतम्। ॐ हनुमते पवननन्दनाय रामचन्द्राय वेदसे भजे नित्यं महावीरो धनं देहि च नमस्कृतम्। ॐ हनुमते पवननन्दनाय रामचन्द्राय वेदसे भजे नित्यं महावीरो धनं देहि च नमस्कृतम्। ॐ हनुमते पवननन्दनाय रामचन्द्राय वेदसे भजे नित्यं महावीरो धनं देहि च नमस्कृतम्। ॐ हनुमते पवननन्दनाय रामचन्द्राय वेदसे भजे नित्यं महावीरो धनं देहि च नमस्कृतम्। ॐ हनुमते पवननन्दनाय रामचन्द्राय वेदसे भजे नित्यं महावीरो धनं देहि च नमस्कृतम्। ॐ हनुमते पवननन्दनाय रामचन्द्राय वेदसे भजे नित्यं महावीरो धनं देहि च नमस्कृतम्। ॐ हनुमते पवननन्दनाय रामचन्द्राय वेदसे भजे नित्यं महावीरो धनं देहि च नमस्कृतम्। ॐ हनुमते पवननन्दनाय रामचन्द्राय वेदसे भजे नित्यं महावीरो धनं देहि च नमस्कृतम्। ॐ हनुमते पवननन्दनाय रामचन्द्राय वेदसे भजे नित्यं महावीरो धनं देहि च नमस्कृतम्। ॐ हनुमते पवननन्दनाय रामचन्द्राय वेदसे भजे नित्यं महावीरो धनं देहि च नमस्कृतम्। ॐ हनुमते पवननन्दनाय रामचन्द्राय वेदसे भजे नित्यं महावीरो धनं देहि च नमस्कृतम्। ॐ हनुमते पवननन्दनाय रामचन्द्राय वेदसे भजे नित्यं महावीरो धनं देहि च नमस्कृतम्। ॐ हनुमते पवननन्दनाय रामचन्द्राय वेदसे भजे नित्यं महावीरो धनं देहि च नमस्कृतम्। ॐ हनुमते पवननन्दनाय रामचन्द्राय वेदसे भजे नित्यं महावीरो धनं देहि च नमस्कृतम्। ॐ हनुमते पवननन्दनाय रामचन्द्राय वेदसे भजे नित्यं महावीरो
धनं देहि च नमस्कृतम्। ॐ हनुमते पवननन्दनाय रामचन्द्राय वेदसे भजे नित्यं महावीरो धनं देहि च नमस्कृतम्। ॐ हनुमते पवननन्दनाय रामचन्द्राय वेदसे भजे नित्यं महावीरो धनं देहि च नमस्कृतम्।